अन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः प्रातस्मरणीयाः अस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्री सोमनाथचरणाः, भगवन्तः पुराणपुरुषोत्तमाः, अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेऽपि नैष्ठिकाः शुश्रूषवः सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य परमया करुणया विभोर्वात्सल्येन च अद्य पुनरेकवारमस्माभिः भाद्रपदमासे कृष्णपक्षे अष्टम्यां भृगुवासरे एतदनुसारम् अक्टोबर् मासस्य 6 दिनाङ्के त्रयोविंशति-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं वयं मङ्गलाचरणपूर्वकम् एतस्य सद्ग्रन्थस्य यात्रां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। विवेकचूडामणिरिति भगवत्पादानाम् एकः दार्शनिकग्रन्थः अस्ति, प्रकरणग्रन्थः अस्ति। एतस्मिन् प्रकरणग्रन्थे दार्शनिकसिद्धान्ताः निरूपिताः सन्ति। यथा उपनिषत्सु आत्मविद्या भवति, ब्रह्मविद्या भवति, तत्त्वज्ञानं भवति, रहस्यविद्या भवति, तद्वदत्र विवेकचूडामणौ अपि मानवदेहस्य कल्याणं कुत्र निहितं, का नाम आत्मविद्या, तर्हि अत्र भगवत्पादैः तन्निरूपितं वर्तते। ब्रह्म सत्यमस्ति, जगत् मिथ्या अस्ति इत्यस्य विवेचनं कुर्वाणः अत्र इदं प्रतिपादयन्ति यत् जगत् ब्रह्मणः कार्यमस्ति, सत् कारणम् अस्ति इत्यस्मिन् सन्दर्भे अस्माभिः इदं ज्ञातं यत् सत्यं यदि स्यात् जगदे तदात्मनोऽनन्तत्वहानिर्निगमाप्रमाणता असत्यवादित्वमपि ईशितुः स्यादेतत्त्रयं साधुहितं महात्मनाम्। एतादृशः अयम् एकः अग्रिमः श्लोकः अत्र स्पष्टतां करोति यत् एकः दोषः भवति। कुत्र दोषः भवति, कस्मिन् विषये दोषः भवति, तर्हि यदि अस्माभिः जगत् सत्यमस्ति इति स्वीकृतं चेत् कः दोषः इत्यस्य अत्र निरूपणं भगवत्पादैः कृतं वर्तते। पूर्वम् अस्माभिः ज्ञातं यद् मनसः या भ्रान्तिः अस्ति सा भ्रान्तिः एव विवर्तवादः अस्ति। विवर्तशब्दः संस्कृतभाषायां प्रसिद्धः कश्चित् शास्त्रस्य लाक्षणिकशब्दः अस्ति। कस्यचित् शास्त्रस्य अयं शब्दः लाक्षणिकशब्दः वर्तते, विवर्तशब्दः। तर्हि विवर्तशब्दस्य अर्थः भवति मनसः भ्रान्ति।
यथा महाभारते दुर्योधनः जले स्थलं स्थले जलं च पश्यति विश्वकर्मणः या रचना वर्तते तस्यां रचनायां तस्य मनसि तादृशः भावः समुत्पन्नः भवति यदत्र जलमस्ति अत्र स्थलमस्ति। तर्हि मनसः इयं भ्रान्तिः वर्तते। तस्यै भ्रान्त्यै अयं शब्दः प्रयुक्तः अस्ति, विवर्त शब्दः। तर्हि अत्र अस्माभिः इदं ज्ञेयमस्ति यत् भगवत्पादाः कथयन्ति सत्यं यदि स्यात् जगदे तदात्मनो इत्यस्य श्लोकस्य आदौ अस्माभिः पदच्छेदः स्वीकर्तव्यः भवति। सत्यं यदि स्यात् जगत् एतत् आत्मनः अनन्तत्वहानिः निगम अप्रमाणता असत्यवादित्वम् अपि ईशितुः स्यात् न एतत् त्रयं साधु हितं महात्मनाम् महापुरुषाणां मतानुसारं यदि अस्माभिः विचार्यते चेदत्र त्रयः दोषाः भवन्ति। साहित्य परंपरायां शास्त्र परंपरायां कस्यापि वस्तुनः यदि एकं लक्षणं भवति चेत् तस्य लक्षणस्यापि त्रयः केचन गुणपक्षाः निरूपिताः सन्ति। तत्र त्रयः दोषाः न स्युः चेदेव तद् लक्षणं भवति इति अस्माकं पूर्वाचार्यैः उक्तं वर्तते। ते त्रयः दोषाः के सन्ति? तर्हि तदर्थम् उक्तं वर्तते त्रिदोष शून्यत्वं लक्षणत्वम्। यत्र त्रयः दोषाः न भवन्ति तत्र एव लक्षणं भवति। तर्हि अत्र जगतः लक्षणं कर्तव्यमस्ति इति न, किन्तु यदि कश्चित् भौतिकवादी वदति यत् ब्रह्म सत्यं जगत् सत्यम् उभयमपि सत्यमस्ति, तर्हि अत्र भगवत्पादाः कथयन्ति तथा नास्ति, तथा नास्ति। ब्रह्म सत्यमस्ति, जगत् मिथ्या अस्ति। अत्र भगवत्पादाः पुनः कथयन्ति सत्यं यदि स्यात् जगत्, यदि एतत् जगत् सत्यं स्यात् चेत् किं भवितुमर्हति? अत्र यदि इति अव्ययपदं वर्तते। कदाचित् यदि एकवारमपि अस्माभिः तथा विचार्यते यत् जगत् सत्यमस्ति तर्हि तत्र त्रयाणां दोषाणां संभावना वर्तते। ते त्रयः दोषाः के सन्ति? तर्हि तत्र प्रथमः दोषः अस्ति आत्मनः अनन्तत्वहानिः इति प्रथमः दोषः। कारणं जगत् सत्यं भवति चेत् आत्मा अनन्तः अस्ति इत्यत्र हानिः भवति। एकः आत्मा एव अनन्तः अस्ति इति पश्चात् वक्तुं न शक्यते, अपि तु सम्पूर्णं जगत् अपि अनन्तत्वं धारयति इति वक्तुं शक्यते। यथा परमात्मनः सत्ता सर्वेषु कालेषु सर्वासु अवस्थासु वर्तते, तद्वत् आत्मनः अपि सत्ता सर्वेषु कालेषु सर्वासु अवस्थासु वर्तते। यावद् आयुः परमात्मनः अस्ति तावदेव आयुः आत्मनः अपि वर्तते इति ममेवांशो जीवलोके जीवभूतः सनातनः इति भगवद्गीतायाः पंचदशोऽध्यायः निगदति, सूचयति। यथा सनातनः प्राचीनः शाश्वतः परमात्मा वर्तते तद्वद् एव आत्मा अस्ति। तस्यैव अंशभूताः वयं सर्वेपि। तर्हि एतस्मिन् सन्दर्भे भगवत्पादाः कथयन्ति जगत् सत्यमिति अस्माभिः न स्वीकर्तव्यम्। यदि वयं स्वीकुर्मः चेत् तत्र त्रयः दोषाः सन्ति, त्रयः दोषाः सन्ति। तत्र प्रथमः दोषः अस्ति आत्मनः अनन्तत्वहानिः। अत्र हानिः भवति। आत्मा अनन्तः अस्ति, निर्गुणः अस्ति, निराकारः अस्ति, शाश्वतः अस्ति, सनातनः अस्ति, पुराणः अस्ति, अच्छेद्यः अस्ति, अदाह्यः अस्ति, अक्लेद्यः अस्ति, अशोष्यः अस्ति। एतत् सर्वमपि मिथ्या भविष्यति। कारणं यदि जगत् सत्यमस्ति चेत् एते सर्वेपि गुणाः, एतानि सर्वाण्यपि विशेषणानि जगति अपि आगमिष्यन्ति। अत्र भगवत्पादाः तथा कथयन्ति न, परमात्मनः कार्यमस्ति जगत्, आत्मा परमात्मनः कार्यं नास्ति, आत्मा एव परमात्मा अस्ति इति कृत्वा अत्र एका हानिः भवति। अतः प्रथमः दोषः अत्र निरूपितः वर्तते अनन्तत्वहानिः, आत्मनः अनन्तत्वहानिः इति
प्रथमा हानिः अस्ति। यदि एकं वाक्यम् अस्माभिः मिथ्या स्वीक्रियते, विपरीतरूपेण स्वीक्रियते, तद्वाक्यं किम् अस्ति? भवतु अस्माकं चेतसि अयं प्रश्नः न समुत्पन्नः। कः प्रश्नः? जगत् सत्यमिति वयं न वदामः। न वदामः नाम एतस्मिन् विषये यदि अस्माभिः विचारः न कृतः, कारणम् एकः पक्षः तादृशः अस्ति येन पक्षेण तथा उक्तं वर्तते यत् ब्रह्म सत्यं जगत् सत्यम्, एतद्द्वयमपि स्वीकुर्वन्तु, वार्तां पूर्णां करोतु। भगवत्पादाः आदौ एव कथयन्ति नाम अयं पक्षः पश्चादागतः, किन्तु भगवत्पादैः समाधानम् आदौ एव प्रदत्तं वर्तते। यदि एकवारमपि वयं तथा विचारयामः यत् जगत् सत्यमस्ति चेत् तत्र त्रयः दोषाः सन्ति। तत्र प्रथमः दोषः अस्ति आत्मनः अनन्तत्वहानिः इति प्रथमः दोषः अत्र निरूपितः। द्वितीयः दोषः कः? तर्हि उक्तं निगम अप्रमाणता। वेदानां प्रामाण्यं यदस्ति तत् प्रामाण्यमपि निरर्थकं भविष्यति। कारणं वेदानामपि अयं डिम्डिम् घोषः वर्तते यत् जगत् मिथ्या। तर्हि वेदानामपि अप्रामाणिकता भविष्यति, वेदानामपि अप्रामाण्यं भविष्यति। वेदाः अपि मिथ्या कथयन्ति इति एकः सन्देशः समाजं प्रति गमिष्यति। वेदेषु यदुक्तमस्ति तदेव सर्वत्र वर्तते। भगवतो वेदव्यासः पश्चात् जातः, किन्तु तेन वेदव्यासेन वेदानाम् एव विस्तारः कृतः इति कृत्वा व्यासोच्छिष्टं जगत् सर्वमिति उच्यते। यदि अस्ति तदन्यत्र, यन्नेहास्ति न तत्क्वचिदिति उच्यते। पश्चात् वेदस्य वचनमपि सिद्धं न भविष्यति, वेदव्यासस्य वचनमपि सिद्धं न भविष्यति। विव्यास वेदान् यस्मात् स तस्माद् व्यास इति स्मृतः। व्यास शब्दे एव वेदानां विस्तारः इति अर्थः निगूहितः वर्तते। तर्हि अत्र द्वितीयः दोषः भवति, एतद्वचनं यदि अस्माभिः स्वीक्रियते यत् जगत् सत्यमस्ति, कल्पनां कुर्मः यत् जगत् सत्यमस्ति इति अस्माभिः उक्तं। शास्त्राणि कथयन्ति, भवन्तः वदन्ति इति पर्याप्तं नास्ति, किन्तु यद् वदन्ति तत् सिद्धं कर्तव्यं भवति। तर्हि जगत् सत्यम् इति भवता उक्तं चेत् इदानीं सिद्धं कुर्वन्तु। एकवारमपि यदि सिद्धं भवति यत् जगत् सत्यमस्ति चेत् एते त्रयः दोषाः तत्र समुत्पन्नाः सन्ति। एवं च दोषाः सन्ति चेत् अयं भवतां गुणपक्षः अस्ति इति वयं न स्वीकुर्मः, पश्चात् एतत् सिद्धं न भविष्यति। तर्हि द्वितीयः दोषः भवति वेदानाम् अप्रामाणिकता। कारणं वेदेषु अपि उक्तं वर्तते, उपनिषत्सु अपि इदं प्रोक्तं वर्तते यत् इदं जगत् शाश्वत नास्ति। अप्रामाणिकता, वेदानाम् अप्रामाणिकता विषये उक्तम्। यदि जगत् सत्यमिति उक्तं चेत् वेदानाम् अप्रामाण्यं सिद्धं भविष्यति। एवं च तृतीयः दोषः तत्र उक्तं वर्तते, असत्यवादित्वमपि ईशितुः। ईशितुः ईश्वरस्य परमात्मनः अपि असत्यवादित्वं। भगवान् अपि असत्यं वदति इति सिद्धं भविष्यति यदि एकवारं जगत् सत्यमस्ति इति उक्तं चेत्। जीवात्मा कदाचित् असत्यं वदति, परमात्मा असत्यं न वदति, किन्तु यदि जगत् सत्यम् इति अस्माभिः उक्तं चेत् परमात्मा अपि मिथ्या वदति इति सिद्धं भविष्यति। अतः अत्र त्रयः दोषाः सन्ति। अस्माभिः एतस्य अनुसन्धानं कर्तव्यम्। यदि जगत् सत्यमस्ति इति उक्तं चेत् आत्मा अनन्तः नास्ति, वेदानां प्रामाणिकता नास्ति, ईश्वरः अपि असत्यं वदति इति त्रयः दोषाः सम्भवन्ति इति कृत्वा महापुरुषाः कथयन्ति एतद् नोचितम्, न साधु, न वाञ्छनीयं, न कल्पनीयं, न विचारणीयं, न स्वीकर्तव्यम्, अपितु एतद् मिथ्या अस्ति। अत्र अस्माकं हितं न निहितम्। एतस्मिन् विषये अस्माकं हितं निहितं नास्ति। कस्मिन् पक्षे अस्माकं हितं निहितं नास्ति? जगत् सत्यम् इति कथने अस्माकं हितं निहितं नास्ति। जगत् सत्यं नास्ति, जगत् मिथ्या अस्ति। कालस्य प्रभावः जगति पतति इति कृत्वा जगत् सत्यं नास्ति एतदपि कथयितुं शक्यते।
कालस्य प्रभावः। तर्हि जगतः नाशः अस्ति, समये समये एतस्य जगतः प्रलयः भवति, आत्मनः प्रलयः न भवति, परमात्मनः प्रलयः न भवति इति कृत्वा जगत् सत्यम् एतदपि वक्तुं न शक्यते। जगत् मिथ्या अस्ति, यस्य नाशः निश्चितः, अस्माकं शरीरस्य नाशः निश्चितः इति कृत्वा इदं शरीरं सत्यं नास्ति। तद्वत् एतस्मिन् शरीरे स्थितः यः आत्मा अस्ति तस्य आत्मनः नाशः नास्ति इति कृत्वा आत्मा सत्यः। जगतः नाशः निश्चितः अस्ति इति कृत्वा जगत् सत्यम् इति वक्तुं न शक्यते। अतः अत्र उक्तम् अनन्तत्वहानिः। ब्रह्मतत्त्वं व्यापकं तत्त्वमस्ति, सर्वत्र अस्ति, अनन्ततत्त्वमस्ति। यावन्तः गुणाः परमात्मनि सन्ति तावन्तः गुणाः आत्मनि अपि सन्ति इति कृत्वा अस्माभिः अयं सिद्धान्तः न स्वीकर्तव्यः। एतस्मिन् विषये विचारः अधिकः न कर्तव्यः। त्रिभिः शब्दैः एव भगवत्पादैः इदं सिद्धं कृतं यत् जगत् सत्यं नास्ति। एतत् जगत् सत्यं नास्ति। यदि एतत् जगत् सत्यम् अस्ति इति भवन्तः विचारयन्ति कथयन्ति चेत् अत्र त्रयः दोषाः सन्ति। जगत् सत्यं नास्ति इति सिद्धं कर्तुम् अत्र त्रयः सिद्धान्ताः वर्णिताः सन्ति। तर्हि आत्मनः यद् आनन्त्यम् अस्ति, अनन्ततायाः भावः आनन्त्यम् इति उक्तम्। आनन्त्यं यदस्ति, आत्मा अनन्तः अस्ति अर्थात् अन्तरहितः अस्ति। अन्तः नास्ति यस्य सः अनन्तः। तर्हि आत्मा अनन्तः अस्ति। यदि जगत् सत्यमस्ति चेत् आत्मा परिच्छिन्नः भवति। परिच्छिन्नः नाम यस्य नाशः निश्चितः अस्ति तादृशः भविष्यति अयम् आत्मा। आत्मा अनन्तः न भविष्यति। एवं च उपनिषत्सु यदुक्तम् अस्ति तदपि मिथ्या भविष्यति। उपनिषत्सु आत्मनः एव वर्णनं विहितं वर्तते। कोऽयमात्मा इत्येव उक्तमस्ति। तर्हि अत्र प्रथमः दोषः यः अत्र दर्शितः वा प्रथमः एकः पक्षः भगवत्पादैः एव उपस्थापितः स च पक्षः अस्ति अनन्तत्वहानिः। आत्मनः अनन्तत्वहानिः इति प्रथमः पक्षः। यदि जगत् सत्यम् अस्ति चेत् आत्मनः अनन्तत्वहानिः इति प्रथमः एकः पक्षः। द्वितीयः पक्षः अस्ति निगम अप्रामाण्यम्, वेदानाम् अप्रामाण्यम्, श्रुतेः अप्रामाणिकता इति अयं द्वितीयः पक्षः। श्रुतयः सन्ति ताः सर्वाः मिथ्याः सन्ति। वेदैः यदुक्तं, वेदेषु यदुक्तं तत्सर्वं निरर्थकमस्ति इति सिद्धं भविष्यति। ब्रह्म सत्यं, जगत् मिथ्या, एतदेव अस्माभिः वक्तव्यं भवति। किन्तु यदि वयं वदामः ब्रह्म सत्यं जगत् सत्यं, तर्हि उपनिषत्सु वेदेषु यः अयं सिद्धान्तः दृढतया उपस्थापितः वर्तते तस्य सिद्धान्तस्य प्रामाणिकता न भविष्यति। उपनिषत्सु उक्तं वर्तते। यदि अस्माभिः उपनिषदाम् अभ्यासः कृतः अस्ति, वेदवचनानि एव सन्ति। तत्र परमादरणीयाः पूज्याः प्रातस्मरणीयाः श्री जगद्गुरवः कृपालुजी महाराजाः एतस्मिन् सन्दर्भे वदन्ति, यदा यदा तेषां प्रवचने उपनिषद् वचनानि आगच्छन्ति तदानीं तदानीं ते वदन्ति अत्र वेदः वदति। उपनिषद् वचनानि नाम वेदवचनानि एव इति कृत्वा एकं नाम वर्तते वेदान्तत्वम्। वेदानाम् अन्तिमो भागः उपनिषद अर्थात वेदानाम् अन्तिमो भागः। प्रथमः भागः अस्ति, प्रथमं सोपानम् अस्ति वेदः, द्वितीयं सोपानम् अस्ति ब्राह्मणग्रन्थः, तृतीयं सोपानम् अस्ति आरण्यकग्रन्थः, चतुर्थं सोपानम् अस्ति उपनिषद्ग्रन्थाः। अतः उपनिषद्ग्रन्थान्ते पुनः आविर्भावः पञ्चमसोपानस्य न जातः। अतः उपनिषद वचनानि नाम वेद वचनानि। अत्र वेदः वदति, अत्र वेदः कथयति, तद्वत्। तर्हि वेदेषु, ब्राह्मणग्रन्थेषु, आरण्यकग्रन्थेषु, उपनिषत्सु
यदुक्तम् अस्ति तेषां सर्वेषामपि वचनानाम् अप्रामाणिकता भविष्यति। प्रामाण्यपुरस्सरम् प्रमाणपुरस्सरम् अत्र उक्तमस्ति इति सिद्धं न भवति। अतः अस्माभिः उपनिषद्वचनानि इति उच्यते। यदि अस्माभिः उपनिषद्वचनानि इति उच्यते चेत् आरण्यकग्रन्थानां ब्राह्मणग्रन्थानां वेदानामपि तत्र स्वीकृतिः आगच्छति, तर्हि अत्र निगम अप्रामाणिकता अपि भविष्यति। अतः अस्माभिः जगत् सत्यमिति कदापि न वक्तव्यम्। वक्तव्यं चेत् सिद्धं कर्तव्यम्। अत्र भगवत्पादाः कथयन्ति यदि भवन्तः जगत् सत्यमस्ति इति कथयन्ति चेत् एतेषां त्रयाणां सिद्धान्तानां किं प्रथमं सर्वादौ एतेषां समाधानं यच्छन्तु, पश्चात् स्पष्टं कुर्वन्तु यत् जगत् सत्यमस्ति इति। भगवत्पादाः कथयन्ति, अहं कथयामि इति न, महापुरुषाः तथा विचारयन्ति, तथा इच्छन्ति यत् यदि जगत् सत्यम् उक्तं चेत् किं किं भविष्यति। अनेन एकेन वचनेन किं किं भविष्यति, कुत्र कुत्र एतस्य वचनस्य प्रभावः पतिष्यति इति उक्तं वर्तते। तर्हि प्रथमः यदि जगत् सत्यम् इति उक्तं चेत् एतस्य वचनस्य प्रथमः प्रभावः पतति आत्मनः यद् अनन्तत्वम् अस्ति तत्र एकः प्रश्नः समुत्पन्नः भवति। द्वितीयः प्रश्नः समुत्पन्नः भवति वेदानां प्रामाण्यविषये किम्। तृतीयः प्रभावः पतति यद् ईश्वरेण यदुक्तमस्ति यत्र यत्र भगवद्वचनानि तस्मिन् सन्दर्भे सन्ति तेषां वचनानां किम्। परमात्मा कदापि वदतो व्याघात् न करोति। एकवारम् एतस्मिन् विषये एकस्मिन् विषये इत्थम् उक्तं, द्वितीयवारं तस्मिन्नेव विषये विपरीतं विभिन्नं च उक्तं। मनुष्यस्य अयं स्वभावः, परमात्मा तथा न कथयति। तस्य वचनानि तु नैरन्तर्येण त्रिकालाबाधितानि वचनानि सन्ति। सर्वेषु युगेषु सर्वेषु कालेषु माम् अनुस्मर युध्य च इति भगवान् वदति। अहं यद् वदामि तत् त्रिकालाबाधितं सत्यं भवति इति कृत्वा तथा नास्ति यद् एतस्य वचनस्य प्रभावः एतस्मिन् समये एव वर्तते अग्रे नास्ति इति। तर्हि परमात्मना अपि यदि उक्तं वर्तते यद् इदं जगत् सत्यं नास्ति, अहम् एकः एव अस्मि, एकोऽहं बहुस्यां प्रजायै, तर्हि स एव परमात्मा भवति। एकं सद्विप्रा बहुधा वदन्ति इति उक्तमस्ति। तर्हि तत्र एकं तत्त्वं नाम ब्रह्मतत्त्वमेव उक्तमस्ति। तस्य ब्रह्मतत्त्वस्यैव अस्माभिः चर्चा चिन्तनं च कर्तव्यं वर्तते, न तु जगतः विचारः। जगति विचारः कर्तव्यः, जगतः विचारः न कर्तव्यः। कारणं जगत् सत्यं नास्ति। अस्माकम् उपस्थितिः जगति वर्तते इति कृत्वा अत्र जगति इति सप्तमी एकवचनं, जगति अस्माकं स्थितिः अस्ति इति कृत्वा जगति स्थित्वा अस्माभिः विचारः क्रियते, किन्तु जगतः विचारः न कर्तव्यः, जगदीशस्य विचारः कर्तव्यः इति अत्र उक्तम्। अतः तृतीयः पक्षः स्थापितः वर्तते, असत्यवादित्वम् अपि ईशितुः। अत्र ईशितुः नाम ईश्वरस्य, परमात्मनः असत्यवादित्वम्। ईश्वरः अपि असत्यं वदति इति स्पष्टं सिद्धं च भविष्यति। एवं च भगवत्पादाः कथयन्ति महापुरुषाः एतादृशं कदापि न विचारयन्ति यद् स्वकीयस्य पक्षस्य उपस्थापनायै ईश्वरः असत्यं वदति इति पक्षं स्थापयति। महापुरुषाणाम् अयं सिद्धान्तः नास्ति। ते कदापि इत्थं न विचारयन्ति यद् अहं यत् कथयामि तत् सत्यम्। महापुरुषाः तथा कथयन्ति इदं सत्यमस्ति, इदं सत्यमस्ति, किन्तु इदमेव सत्यमस्ति इति ते कदापि न वदन्ति। अतः अत्र इदं तृतीयं वचनं वर्तते यत् ईश्वरः अस्माकं प्रवक्ता अस्ति, आदिवक्ता अस्ति। श्रीमद्भगवद्गीतायां यथा योग विषये ज्ञान विषये या एका परंपरा दर्शिता वर्तते, इमं विवस्वते योगं प्रोक्तवान् अहमव्ययं विवस्वान् मनवे प्राह मनुरीक्ष्वा कवे ब्रवीत्। तर्हि तत्र यः उपक्रमः दर्शितः वर्तते, या परंपरा दर्शिता वर्तते, तत्र अर्जुनः अपि तत्र प्रश्नं करोति। तस्मिन् समये भवतः उपस्थितिः आसीत्, कया रीत्या अहं स्वीकर्तुं शक्नोमि। तर्हि भगवता तत्र उक्तं वर्तते, बहूनि मे व्यतीतानि जन्मानि तव चार्जुन
मम बहुनी जन्मानि व्यतीतानि तवापि बहुनी जन्मानि व्यतीतानि किन्तु मम यानि जन्मानि व्यतीतानि तानि अहं जानामि त्वं न वेत्सि त्वं न जानीसि त्वं न जानासि एतस्मिन् विषये। तर्हि अत्र उक्तं वर्तते यत् असत्यवादित्वम् अपि ईशितुः। ईश्वरः असत्यं वदति, उपनिषद् वचनानि अपि असत्यानि सन्ति, एवं च आत्मनः आयुः चिरन्तनं नास्ति इति भविष्यति। तर्हि ईश्वरस्यैव एकस्य सत्ता अस्ति इति पश्चात् न भविष्यति। पश्चात् तु जगतः अपि सत्ता अस्ति इति वक्तुं शक्यते। कारणं यदि जगत् सत्यमिति अस्माभिः प्रोक्तं, निगदितं, भाषितं चेत् अत्र यदि इति अव्ययपदं बहु महत्वपूर्णं वर्तते। अतः इदं प्रोक्तं यत् इदं जगत् सत्यं नास्ति। यदि एकवारम् अस्माभिः विचार्यते इदं जगत् सत्यं चेत् एतस्य वचनस्य कुत्र कुत्र प्रभावः पतति तदपि ज्ञातुं द्रष्टुं शक्यते। तर्हि एवं प्रकारेण विद्वांसः निष्कर्षरूपेण कथयन्ति यद् आत्मा अनन्तः अस्ति, श्रुति प्रमाणं सर्वोत्कृष्टं प्रमाणमस्ति, ईश्वरवचनानि कदापि मिथ्या न भवन्ति इति कृत्वा अस्माभिः इदं वचनं न स्वीक्रियते यदिदं जगत् सत्यमस्ति। एतस्य श्लोकस्य इदमेव तात्पर्यम् अस्ति। तर्हि अस्माभिः निर्णयः कर्तव्यः, एकः निष्कर्षः प्राप्तव्यः। सः निर्णयः अस्ति, सः निष्कर्षः अस्ति जगत् सत्यं नास्ति। विचारः कर्तव्यः। कस्मिन् विषये? एतस्मिन् विषये। एतस्मिन् विषये नाम यदि जगत् सत्यम् अस्ति चेत् किम्? चेत् इदमिदं तत्र भवति, एतादृशम् एतादृशं भवति। अतः विद्वद्भिः सम्भूय अयं निर्णयः कृतः यत् जगत् सत्यं नास्ति। निष्कर्षः प्राप्तः, एतादृशः निष्कर्षः प्राप्तः यत् जगत् सत्यं नास्ति। भगवत्पादैः यदुक्तमस्ति ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः। अत्र जीवो ब्रह्मैव नापरः इत्यत्र अद्वैतवादः अनेन वचनेन स्पष्टं भवति। यः एव अस्माभिः चर्चा कृता आसीत् भगवत्पादेन श्रीमच्छङ्कराचार्येण कदापि कुत्रापि यावद् मया तेषां साहित्यं, तेषां वचनानि, तेषां ग्रन्थाः अधीताः सन्ति, पठिताः सन्ति, श्रुताः सन्ति, तदाधारेण वक्तुं शक्यते यत् भगवत्पादैः कदापि कुत्रापि तादृशं न उक्तं यत् अद्वैतवादः मया स्थापितः, अद्वैतवादस्य अहं पुरस्कर्ता, मम वादः अद्वैतवादः इति भगवत्पादैः कदापि न उक्तं। किन्तु तेषां ग्रन्थेषु वचनानि तादृशानि सन्ति यत्र इदं स्पष्टं भवति, तानि वचनानि श्रुत्वा इदं सिद्धं भवति यत् भगवत्पादानां श्रीमच्छङ्कराचार्याणां वादः स्यात् अद्वैतवादः। तस्य इदमेकं प्रमाणं जीवो ब्रह्मैव नापरः। अनेन वचनेन वक्तुं शक्यते यत् भगवत्पादानां सिद्धान्तः अस्ति अद्वैतवादः। अद्वैतवादः भगवत्पादानां सिद्धान्तः। तर्हि अत्र अस्माभिः अयं निर्णयः कृतः। अस्माभिः नाम विद्वांसः कथयन्ति। कारणम् अत्र भगवत्पादैः उक्तं, किमुक्तम्? एतत्त्रयं साधु हितं महात्मनां। ये महात्मानः सन्ति ते तथा विचारयन्ति, ते तथा कथयन्ति, ते तथा प्रेरयन्ति, तस्मिन् निष्कर्षे आगच्छन्ति महात्मानः ये सन्ति, महापुरुषाः ये सन्ति। एतस्मिन् विषये दार्शनिकं चिन्तनं येषां वर्तते ते महापुरुषाः तादृशाः सन्ति। ते निष्कर्षरूपेण इदं कथयन्ति यत् इदं जगत् मिथ्या अस्ति, असत्यमस्ति। एतादृशः निर्णयः तैः प्रदत्तः। भगवत्पादाः कथयन्ति एतस्मिन् विषये दृढरूपेण इदमित्थमस्ति इति कथयामि न, महापुरुषाणाम् इत्थं चिन्तनं वर्तते। अस्माकं तु संसर्गः, सम्पर्कः तादृशः नास्ति महापुरुषैः सह, किन्तु भगवत्पादानां तु अस्ति। एवं च महापुरुषाः कदापि तादृशं न वदन्ति यद् इदम् अहं कथयामि। एतस्मिन् विषये महापुरुषाः एतादृशं कथयन्ति। अत्र इदमस्माभिः ज्ञातम्। इतः परमग्रे ईश्वरो वस्तु तत्त्वज्ञो न चाहं तेष्वस्थितः न च मत्स्थानि भूतानीत्येवमेव व्यचीकृपत्। अनुष्टुप् छन्दसि अयं श्लोकः वर्तते। आदौ
पदच्छेदः। ईश्वरः वस्तुतत्त्वज्ञः न च अहं तेषु अवस्थितः न च मत्स्थानि भूतानि इति एवं व्यतिकृपत् इति पदच्छेदः अस्ति। तो अयं सरलः श्लोकः वर्तते। कः ईश्वरः यदि कश्चित् पृच्छति कः ईश्वरः इति एकः प्रश्नः, भगवत्पादाः समाधानं यच्छन्ति। यदि कश्चित् पृच्छति आगत्य, वयं तत्र स्थिताः, कश्चित् आगत्य पृच्छति कः ईश्वरः, ईश्वरस्य का व्याख्या, तर्हि अस्माभिः किम् उच्यते, कर्तुम् अकर्तुम् अन्यथा कर्तुं समर्थः ईश्वरः। इयमेका व्याख्या अस्माभिः श्रुतिपरम्परया श्रुता वर्तते इति कृत्वा वयं वदामः। कः ईश्वरः, तर्हि अत्र उक्तम् सर्वेषामपि पदार्थानां वस्तूनां रहस्यं जानाति सः ईश्वरः। अस्माभिः ये पदार्थाः विलोकिताः, यानि यानि वस्तूनि अस्माभिः विलोकितानि, कदाचित् तेषां पदार्थानां वस्तूनां नामानि अस्माकं स्मृतिपटले सन्ति, रूपाणि कदाचित् अस्माकं स्मृतिपटले सन्ति, किन्तु तेषां सर्वेषामपि पदार्थानां वस्तूनां रहस्यं वयं न जानीमः। रहस्यं न जानीमः। रहस्यविषये तु अस्माकम् अज्ञानता एव वर्तते इति कृत्वा परमात्मा 84 लक्ष परिमिताः योनयः सन्ति, तासां सर्वासां योनीनां यद् रहस्यमस्ति, यद् महत्त्वमस्ति, यद् स्वरूपमस्ति, तत्सर्वम् ईश्वरः जानाति, वयं न जानीमः। एकोऽपि पक्षः तादृशः नास्ति, सामान्यविषयः अपि तादृशः अस्ति यस्मिन् विषये अस्माकं पूर्णं ज्ञानं नास्ति। यथा उदाहरणार्थं कथयामि, अत्र पिपीलिकाः सन्ति, तर्हि अत्र पिपीलिकाः केन कारणेन सन्ति, कुतः समायान्ति, एतस्मिन् विषये अपि अस्माकं ज्ञानं नास्ति चेत् अन्येषां पदार्थानां वस्तूनां तु ज्ञानविषये का चर्चा कर्तव्या भवति। ईश्वरः रहस्यं जानाति। अत्र पिपीलिकाः सन्ति, अत्र पिपीलिकानाम् आगमनस्य किं रहस्यं, ज्ञानं नास्ति। कश्चित् संशोधकः एतस्मिन् विषये आगत्य संशोधनं यदि कुर्यात् चेत् कदाचित् एकस्मिन् निष्कर्षे आगन्तुं शक्नोति, किन्तु इदं सामान्यम् उदाहरणं तदहं कथयामि। अत्र अधिकः विमर्शः आवश्यकः नास्ति, किन्तु ईश्वरः सर्वेषामपि वस्तूनां पदार्थानां रहस्यं जानाति इति अत्र ईश्वरस्य एका व्याख्या भगवत्पादैः प्रदत्ता वर्तते। जगति विद्यमानानि यानि वस्तूनि सन्ति, जगति विद्यमानाः यावन्तः पदार्थाः सन्ति, तेषां सर्वेषामपि रहस्यं यस्मिन् वर्तते, यः जानाति सः ईश्वरः। अतः इतः परम् अस्माभिः द्वितीया व्याख्या कदाचित् कुत्रचित् देया भवति वा ज्ञेया भवति, सदा सर्वदा देया न भवति, ज्ञेया अपि भवति, ज्ञातुं योग्या ज्ञेया। यदि व्याख्या ज्ञेया अस्ति यत् कः ईश्वरः, तर्हि अस्माभिः इतः परं वक्तव्यं, केवलम् एकं वचनं न वक्तव्यं, कर्तुम् अकर्तुम् अन्यथा कर्तुं समर्थः ईश्वरः, एतावदेव न वक्तव्यं। तत् सत्यमस्ति। अस्माभिः बहुधा श्रुतिपरम्परा इदं श्रुतम्, ईश्वरस्य यदा चर्चा आगच्छति तदानीम् अस्माभिः एतद् वचनम् उच्यते, किन्तु अत्र द्वितीयं वचनम् अस्माभिः ज्ञातं। किं वचनम्? ईश्वरः वस्तुतत्त्वज्ञः। अत्र उक्तम् एतस्मिन् श्लोके ईश्वरो वस्तुतत्त्वज्ञो, तर्हि यानि वस्तूनि सन्ति, ये पदार्थाः सन्ति, तेषां वस्तूनां तेषां पदार्थानां यः तत्त्वज्ञः अस्ति, अत्र तत्त्वज्ञः शब्दस्य अर्थः भवति रहस्य विद्यां जानाति, तत्त्वं जानाति इति तत्त्वज्ञः, रहस्यं जानाति इति रहस्यज्ञः। तर्हि ईश्वरः सर्वेषामपि पदार्थानां वस्तूनां रहस्यज्ञः अस्ति, रहस्यं जानाति। रहस्यं साधूनाम् अनुपदि विशुद्धं विजयते, उत्तररामचरिते महाकवि भवभूति कथयति। महापुरुषाणाम् इदम् एकं चिन्तनमस्ति। अतः अत्र उक्तं, भगवत्पादैः इदम् उक्तं यत् सर्वेषां वस्तूनां पदार्थानां रहस्यं यः जानाति स ईश्वरः। पुनश्च तद् रहस्यं शब्दैः अभिव्यक्तं कर्तुं न शक्यते, अभिव्यक्तुं न शक्यते, तादृशम् इदं रहस्यमस्ति। अतः अयं द्वितीयः गुणः तत्र निर्दिष्टः। महापुरुषाणां समर्थनमपि अस्ति यस्मिन् विषये, तद् रहस्यम्। एवं प्रकारेण
तृतीयः एकः सिद्धान्तः एतस्य श्लोकस्य महत्वपूर्णः प्रदत्तः वर्तते। कः सिद्धान्तः? ईश्वरः तेषु वस्तुषु नास्ति, एवं च ते सर्वेपि मयि सन्ति, न त्वहं तेषु ते मयि इति भगवद्गीतायाः यद्वचनमस्ति तद्वचनमेव भिन्नशब्दैः अत्र भगवत्पादैः प्रतिपादितं वर्तते। न च मत्स्थानि भूतानि इति भगवद्गीतायाम् आगच्छति, कदाचित् 9मे अध्याये आगच्छति। न च मत्स्थानि भूतानि इत्येवमेव व्यतिकृपत् एवं प्रकारेण उक्तं वर्तते, न चाहं तेष्वस्थितः। एवं च मत्स्थानि सर्वभूतानि एतानि वचनानि तत्र निर्दिष्टानि सन्ति। न च मत्स्थानि भूतानि, अत्र अयम् एकः पक्षः उपस्थापितः वर्तते। कः ईश्वरः इत्यस्मिन् सन्दर्भे चर्चा चलति चेत् कः ईश्वरः, ईश्वरस्य स्वरूपं किम्? तर्हि यत्र यत्र ग्रन्थेषु शास्त्रेषु वेदेषु उपनिषत्सु ईश्वरस्य यत् स्वरूपं वर्णितमस्ति, बहुधा एतस्य विषयस्य चर्चा कृता वर्तते श्रीमद्भागवत महापुराणे 11 स्कन्धे। एतादृशः ईश्वरः अस्ति। एतस्मिन् विषये एकः प्रसिद्धः सिद्धान्तः वर्तते। केचन अन्धाः सन्ति नाम नेत्रयोः वस्त्रमाच्छाद्य एकः गजः स्थापितः, येन जनेन यस्मिन् भागे हस्तः प्रसारितः स च भागः यादृशः तेन अनुभूतः ईश्वरः एतादृशः अस्ति इति निरूपणं तेन विहितं वर्तते। अयं सिद्धान्तः अस्माभिः श्रुतः वर्तते। कश्चित् जनः शुण्डां स्पृशति एवं च वदति एतादृशः ईश्वरः अस्ति। केनचित् गजस्य चरणः स्वीकृतः, चरणस्य या स्थूलता आसीत् सा स्थूलता अनुभूता, पश्चात् सः कथयति ईश्वरः एतादृशः अस्ति। एवं प्रकारेण येन या अनुभूतिः कृता, यश्च अनुभवः कृतः, तेन तादृशः ईश्वरः अस्ति इति निरूपितम्। एवं प्रकारेण अत्र उक्तं वर्तते। भवतु, कालः सञ्जातः इति कृत्वा अहम् अत्रैव द्वाभ्यां श्लोकाभ्यां विरमामि। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। ओम।